వెల్కమ్ టు ఈపీజీ పాఠశాల. జె రామకృష్ణः इति मम नामधेयं. तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरणविभागे आचार्योऽस्मि. सम्प्रति ఈపీజీ पाठशालायाः पाठ्यक्रमम् आश्रित्य महाभाष्ये नवाह्निके पस्पशान्निकं मया पाठ्यमानं वर्तते. तत्र कानि पुनः शब्दानुशासनस्य प्रयोजनानि इति शङ्कायां रक्षोहागमलघ्वसन्देहाः प्रयोजनम् इति पञ्चमुख्यप्रयोजनानि प्रोक्तानि. तदनन्तरं ते सुराः इत्यारभ्य त्रयोदश आनुषङ्गिकानि प्रयोजनानि च प्रोक्तानि. तेषु प्रयोजनेषु अद्यतनपाठे नवमं प्रयोजनम् उतत्वः, दशमं सक्तुमिव, एकादशं सारस्वतीं, द्वादशं दशम्यां पुत्रस्य इति चत्वारि आनुषङ्गिकानि प्रयोजनानि समाश्रित्य पाठः प्रचलिष्यते. शब्दानुशासनस्य आनुषङ्गिकप्रयोजनानि प्रोक्तानि यथा ते सुराः, दुष्टशब्दः, यदधीतं, यस्तु प्रयुङ्क्ते, अविद्वांसः विभक्तिं कुर्वन्ति, यो वा इमां, चत्वारि, उतत्वः, सक्तुमिव, सारस्वतीं, दशम्यां पुत्रस्य, सुदेवो असि वरुणा इति. एतावत्पर्यन्तं ते सुराः इत्यारभ्य चत्वारि शृङ्ग इति यावत् अष्टौ प्रयोजनानि पूर्वतनेषु पाठेषु विचारितानि. एतेषाम् अष्टानां प्रयोजनानां विचारणात् परं सम्प्रति चतुर्णां प्रयोजनानां विषये विचारः क्रियते इति. तत्र नवमं प्रयोजनं भवति उतत्वः इति. उतत्वः पश्यन् न शृणोत्येनाम्, उतत्वः पश्यन् न ददर्श वाचम्, उतत्वः शृण्वन् न शृणोत्येनाम्, उतो त्वस्मै तन्वं विसस्रे जायेव पत्ये उशती सुवासाः इति अस्य प्रयोजनस्य स्वरूपम्. इतः पूर्वतनेषु प्रयोजनेष्वपि एवमेव अस्माभिः पठितं यथा एकैकं मन्त्रं स्वीकृत्य तत्तन्मन्त्रे आद्यं पदं यद्वर्तते तदेव स्वीकृत्य प्रयोजनत्वेन वर्ण्यते. यथा सम्प्रति उतत्वः पश्यन् न ददर्शवाचम् इति वर्तते. प्रयोजनं किम् इत्युक्ते उतत्वः इति नाम एकदेशस्य आश्रयणेन उच्यते. ऋग्वेदे अयं मन्त्रः श्रूयते. देवताप्रसादजनकं व्याकरणाध्ययनम् इति अस्य मन्त्रस्य सारः. भिन्नार्थका अन्यतर एकस्त्वोऽन्येतरावपि इति कोशः. एतत् कोशप्रामाण्येन उतत्वः इत्यत्र यः त्वा इति शब्दः श्रूयते अयं शब्दः अन्यः इत्यर्थबोधकः. अनन्तरं तत्र उता इति वर्तते. उताप्यर्थविकल्पयोः इति कोशः. उत शब्दः अप्यर्थकः एवं विकल्पार्थकश्च इति उत शब्दस्य अर्थद्वयं वर्तते. एवं स्थिते अप्यर्थः इत्युक्ते अपि शब्दस्य पुनः अर्थद्वयं वर्तते. यथा समुच्चयः इत्येकः अर्थः, प्रश्नः इत्यपरः अर्थः. तर्हि उतत्वः इत्यत्र उत शब्दः अप्यर्थकः इत्युक्तम्. अपि शब्दस्य द्वौ अर्थौ स्तः. तयोः अर्थयोर्मध्ये प्रकृते कः अर्थः स्वीकर्तव्यः इति चेत् प्रकृते तु उत शब्दस्य
समुच्चयः इत्यर्थः। अध्येतॄणां रीतिः अत्र वर्णिता। नाम व्याकरणाध्येतारः कथं भवन्ति, ते तदध्ययनेन तेषां प्रयोजनं कथम् इति। अत्र इदमुच्यते मनुष्याः सर्वेपि समानपृष्ठाः, समानोदराः, समानपाणिपादाश्च भवन्ति। एवं एते सर्वेपि समानतया अधीयानाश्च भवन्ति, किन्तु एतेषां मध्ये त्वः नाम एकः वाचम् इत्युक्ते वाणीं पश्यन् अपि इत्युक्ते सुष्ठु अभ्यस्यन्यपि नाम तीक्ष्णबुद्धिरपि न पश्यति न जानाति। कुतः? अर्थस्य अनभिज्ञानात्। नाम सर्वेपि छात्राः सन्ति यतः पूर्वमुक्तया रीत्या तेषां पृष्ठोदर पाणिपादादिकं सर्वं तत्र समानतया दृश्यते, किन्तु एकः तीक्ष्णबुद्धिरपि न पश्यति न जानाति। कुतः इत्युक्ते अर्थस्य न विजानाति इति। एवं स्थिते उतत्वः पश्यन् न ददर्श वाचम् इति। पश्यन् न ददर्श नाम एकस्यैव कर्तुः इदं क्रियाद्वयम्। एका तु दर्शनक्रिया, सत्य उभयत्रापि दर्शनक्रिया, किन्तु पश्यन् न ददर्श इति पश्यन् इति शत्रन्तः वर्तमानकालिकः शब्दः, ददर्श इति तु भूतकालिकः शब्दः। कथमनयो द्वयोः समानार्थबोधकत्वम् अत्र इति चेत् अत्र समाधानमुक्तं। न ददर्श इत्यस्य न पश्यति इति व्याख्यानं वस्तुतः मन्त्रे तु उतत्वः पश्यन् न ददर्श वाचम् इति तत्र ददर्श इति मन्त्रे श्रूयते। भाष्यकाराणां व्याख्याने तु न ददर्श इति स्वीकृत्य न पश्यति इति। कथं भूतकालिकस्य शब्दस्य वर्तमानकालिकत्वेन व्याख्यानम् इति चेत् अत्रैव समाधानं। छन्दसि लुङ् लङ् लिटः इत्येकं सूत्रम्। अनेन सूत्रेण वर्तमाने अर्थे अत्र लिट् प्रत्ययः विधीयते, छान्दसोऽयं प्रयोगः। वस्तुतः लोकेपि एतादृशप्रयोगाः लक्ष्यन्ते। कथम् इत्युक्ते माघकाव्ये आरम्भे एव श्लोके वसन् ददर्श इति वर्तते। एवं वसन् इत्युक्ते वर्तमानकालिकः वसनकर्ता श्रीकृष्णः, ददर्श इत्युक्ते भूतकालिकं दर्शनं प्राप्तवान्। कथमिदम् इति चेत् तत्र उक्तं धातुसम्बन्धे प्रत्ययाः इति सूत्रं समाश्रित्य यस्मिन् काले ये प्रत्ययाः विहिताः ते प्रत्ययः अन्यस्मिन् कालेऽपि भवन्ति इति। तद्रीत्या अत्र वसन् ददर्श इत्यत्रापि एवमेव समन्वयः कृतः भवतु। तत्र पुनः शङ्का याति, तर्हि वसन् इति वर्तमानकालिकः प्रयोगः, ददर्श इति भूतकालिकः प्रयोगः। इदानीं द्वयोः एकार्थकत्वं स्वीकृत्य भूतकालिकत्वं वक्तव्यं वा नाम धातुसम्बन्धे प्रत्यय सूत्रानुसारेण, अथवा द्वयोरपि वर्तमानकालिकत्वं वा स्वीकर्तव्यम् इति शङ्कायां तत्र उक्तं तिङन्तोपात्ता या क्रिया सा प्रधानक्रिया भवति इति हेतोः तदनुरोधेन वसन् इति वर्तमानकालः यः वर्तते तस्यापि भूतकालिकत्वेन विपरिणामः कर्तव्यः इत्यादयः अंशाः तत्र प्रोक्ताः धातुसम्बन्धे प्रत्ययाः इति। किन्तु तत्तु लौकिकव्याकरणसम्बद्धं सूत्रं। प्रकृते उतत्वः पश्यन् न ददर्श वाचं न ददर्श इत्यत्र तु वैदिकः प्रयोग इति हेतोः अत्र अनेन सूत्रेण अर्थात् छन्दसि लुङ् लङ् लिटः इति सूत्रेण वर्तमाने अर्थे लट् लकारः
लिट् लकारः विहितः इति जातम्। अनन्तरम् उत त्वः पश्यन् न ददर्श वाचम् उत त्वः शृण्वन् उत त्वः त्वः इत्युक्ते पूर्वोक्तरीत्या एकः शृण्वन् अपि नाम एनां वाचं शृण्वन्नपि न शृणोति यो हि सम्यक् अर्थम् अवबुध्यते तेनैव सा सम्यक् श्रुता भवति। अनया रीत्या एकः पश्यन् अपि न ददर्श अन्यः शृण्वन् अपि न शृणोति वाणीम् इति अस्मिन् मन्त्रे पूर्वार्धेन अविदुषः निन्दा कृता नाम अवैयाकरणस्य निन्दा कृता। उत्तरार्धं तु विद्वांसम् अर्थात् व्याकरणं स्तौति। यथा उतो त्वस्मै तन्वं विसस्रे जायेव पत्ये उशती सुवासाः इति। उतो त्वस्मै अर्थात् कस्मैचित् वैयाकरणाय तन्वं नाम तनुम् इत्यर्थः। स्त्रियां मूर्तिस्तनुस्तनुः इत्यमरकोशः। मूर्तिः तनुः तनूः इत्येवं समानार्थकाः शब्दाः। अत्र तनु इति उकारान्तस्त्रीलिङ्गप्रातिपदिकादौ द्वितीया विभक्तेकवचने सोजसमूट् इत्यादिना सूत्रेण अम् प्रत्यये कृते तनु अम् इत्यवस्थायां शंभु अम् इत्यत्र यथा अमिपूर्वैतसूत्रेण पूर्वरूपं कृतम् अथवा धेनु अम् इत्यत्र यथा पूर्वरूपं कृतं तद्रीत्या अत्रापि पूर्वरूपं प्राप्तं। किन्तु वा छन्दसि इति सूत्रेण तत्पूर्वरूपं वैकल्पिकमिति हेतोः अत्र न प्रवर्तते। यदा न प्रवर्तते इको यणचि इति सूत्रेण उकारस्य स्थाने यणादेशे वकारे तन्वम् इति भवति। तन्वं विसस्रे इति। अत्र पुनः शङ्कायाते भोः अत्र पूर्वसूत्रं वा छन्दसि इति उत्तरसूत्रद्वयेपि इदं वाक्यभेदेन सम्बध्यते। वस्तुतः अमिपूर्वः इति सूत्रादनन्तरं वा छन्दसि इति सूत्रं नास्ति। किं तर्हि वा छन्दसि इति सूत्रानन्तरम् अमिपूर्वः इति वर्तते। तर्हि कथम् इत्युक्ते उत्तरसूत्रद्वयेपि वाक्यभेदेन इदं सूत्रं सम्बध्यते। तेन अकः अमिपरे पूर्वरूपं वा स्यात् इति पूर्वरूपविषये। एवं द्वितीयः अंशः सम्प्रसारणाच्च इति सूत्रेण पूर्वरूपं कृतं तदपि विकल्पेन भवति इति। सम्प्रति सम्प्रसारणस्य उदाहरणं भवति इज्यमानः यज्यमानः इति। वस्तुतः यजधातोः लटि शानजादेशे कर्मणि यकि यकारस्य नाम यजधातोः यकारस्य सम्प्रसारणे कृते इकारे कृते इज्यमानः इत्येव भवेत्। किन्तु तस्यापि सम्प्रसारणस्य वैकल्पिकत्वेन तदभावे क्वचित् यज्यमानः इत्यपि श्रूयते। नंबर 8 तथा च तन्वं नाम तनुं नाम शरीरम् इत्यर्थः। विसस्रे नाम विवृणोति अर्थात् प्रकाशयति। अर्थस्य सम्यक् प्रकाशनं नाम सम्यक् ज्ञानम्। अर्थः सर्वदापि वाचः शरीरं भवति। एवं स्थिते विसस्रे इत्यत्रापि छन्दसि लुङ् लङ् लिटः इति सूत्रेण वर्तमाने लिट् धात्वर्थानां सम्बन्धे सर्वकालेऽपि एते लकाराः वा स्युः इति तत्सूत्रार्थः पूर्वं वर्णितः। एवं स्थिते तन्वं विसस्रे इत्यत्र वि इत्युपसर्गपूर्वक सृधातुः वर्तते। सृधातुश्च गत्यर्थकः। किन्तु सम्प्रति विसस्रे इत्युक्ते प्रकाशने अर्थे अयं विपूर्वक सृधातुः प्रयुक्तः। कथमिदं भवति? यतो हि धातुपाठे यः धातुः पठितः सृधातुः तदर्थः अन्यः। प्रकृते अस्मिन् मन्त्रे स्वीक्रियमाणस्य अर्थः अन्यः। कथमिदम् इति शङ्कायां धातूनाम् अनेकार्थत्वात् इति समाहितम्। एतद्विषये पूर्वं बहुवारम् आगतं।
धातोमनेकार्थत्वं सप्रमाणस्माभिः प्रदर्शितञ्च। अत्र उपमायुक्तया उत्तमया वाचा अन्त्येन पादेन अर्थज्ञस्य वैयाकरणस्य प्रशंसा कृता यथा जायेव पत्ये उशती सुवासाः इति। जाया अर्थात पत्नी यथा विवृत सर्वांगवयवा भूत्वा उशती इत्युक्ते कामयमाना। अत्र उशती इत्यत्र वशकान्तौ इति धातोः लटि शत्रादेशे संप्रसारणे ग्रहिज्येत्या संप्रसारणे च उशती इति भवति। एतत् उशती इत्युक्ते कामयमाना। कस्मै कामयमाना इत्युक्ते पत्ये भर्त्रे प्रेम्णा आत्मानं दर्शयति। कदा इत्युक्ते यदा सुवासाः इत्युक्तं। सुवासाः इत्युक्ते नीरजस्का ऋतुकालेषु तदानीमेव पत्नी अतितमां पुरुषं कामयते। तदैव च सः पुरुषः तां पत्नीं यथावत् पश्यति तस्याः वचनं शृणोति च। कालान्तरे तु इत्युक्ते यदा नीरज सुवासाः न भवति तदानीं तु घनपटेन प्रावृतशरीरां तां पत्नी तथा न पश्यति, तस्याः वचनं न शृणोति च। अतः यः कोऽपि पतिः पत्न्याः वचनं कदा शृणोति इत्युक्ते यदा सा सुवासाः भवति तदानीमेव समग्रतया तां पत्नीं पश्यति, तस्याः वचनं शृणोति च। एवमेव वैयाकरणोऽपि एनां वाचं यथावत् शृणोति इत्यर्थः। तेन सन्तुष्टा सा वाक् वाग्विदे इत्युक्ते वैयाकरणाय स्वम् आत्मानं प्रकाशयति। तदा सः इत्युक्ते वैयाकरणः एनां वाचं पदशः इत्युक्ते प्रकृति प्रत्यय विभागेन विगृह्य पश्यति शृणोति च। अतः वाक् आत्मानं नः इत्युक्ते अस्मान् विवृणयात् इति संकल्प्य व्याकरणशास्त्रम् अध्येतव्यम् इति अस्य मन्त्रस्य आशयः। अयमर्थः भाष्यकृता वर्णितः यथा अपि खल्वेकः पश्यन् न पश्यति, अपि खल्वेकः शृण्वन् न शृणोत्येनाम् इति अविद्वांसम् आह अर्धम् इत्युक्ते पूर्वार्धम् अविद्वांसम् आह। अनन्तरम् उतो त्वस्मै तन्वं विसस्रे इत्युक्ते तनुं विवृणुते। जायेव पत्ये उशती सुवासाः तद्यथा जाया इव पत्न्ये कामयमाना सुवासाः स्वम् आत्मानं विवृणुते। एवं वाक् वाग्विदे स्वात्मानं विवृणुते। अतः वाक् नो विवृणयात् आत्मानम् इत्यध्येयं व्याकरणम् इति। नो इत्युक्ते अस्मान् इत्यर्थः। इत्थं शब्दानुशासनस्य आनुषङ्गिकप्रयोजनेषु उतत्वः इत्याख्यं नवमं प्रयोजनं विचारितम्। अनन्तरं दशमं प्रयोजनं भवति सक्तुमिव इति। सक्तुमिव तित उना पुनन्तो यत्र धीरा मनसा वाचमक्रत अत्रा सखाय सख्यानि जानते भद्रेषां लक्ष्मीर्निहिताधिवाचि। व्याकरणाध्ययनं नाम मोक्षप्रदायकं भवति इति प्रतिपादयति अयं मन्त्रः। अत्र सक्तुमिव तित उना पुनन्तो यत्र धीरा मनसा वाचमक्रत इति वर्तते। यत्र इत्युक्ते व्याकरणे ये धीराः इत्युक्ते ध्यानवन्तः वैयाकरणाः तित उना सक्तुमिव ध्यानयुक्त मनसा
తత్కరణ జ్ఞానేన వాచం అక్రత. అక్రత ఇత్యుక్తే అకృషత, అర్థాత్ అసాధు శబ్దేభ్యః వివిక్తాం కృతవంతః వాణీం తే తత్కారణేన, తే నామ తే వైయాకరణాః, తేన కారణేన శుద్ధచిత్తాః భవంతి. అత్ర అత్ర సఖాయః, అత్ర ఇత్యుక్తే బ్రహ్మ ప్రతిపాదకే శబ్దే శబ్దార్థయోః అభేద బుద్ధ్యా, సఖాయః ఇత్యుక్తే సమాన ఖ్యాతయః అర్థాత్ సమాన జ్ఞానాః తచ్చబ్దే బ్రహ్మైకత్వ జ్ఞానవంతః తేనైవ దృష్టాంతేన సర్వపదార్థేషు బ్రహ్మ నిరూపిత భేద జ్ఞానవంతః అభేద జ్ఞానవంతః సఖ్యాని ఇత్యుక్తే సాయుజ్యాని జానతే అర్థాత్ ప్రాప్నువంతి. యతః ఏషాం ధీరాణాం అర్థాత్ వైయాకరణానాం వాచి వాణ్యాం భద్రా లక్ష్మీః ఇత్యుక్తే శుభా లక్ష్మీః స్వప్రకాశ బ్రహ్మరూపా లక్ష్మీః అధి ఇత్యుక్తే అధికం నిహితా అర్థాత్ స్థితా భవతి ఇది స్థూలతః అస్య మంత్రస్య అర్థః. సంప్రతి వివరణాత్మకం కించిద్ వ్యాఖ్యాయతే. సక్తుం ఇది వర్తతే, సక్తుమివ సక్తుం షచ సమవాయే ఇది ధాతుః. తస్మాత్ ధాతోః సచ్యతే అర్థాత్ సమవాయః క్రియతే ఇత్యర్థే. సితని గమి మసి సచ్య విధాయ కృషిభ్యస్తున్ ఇత్యుణాది సూత్రేణ సచ్ ధాతోః తున్ ప్రత్యయః క్రియతే. సచు తున్ నకార సంబంధలోపే చోక్ ఇది సూత్రేణ చకారస్థన కుత్వే కకారే సకృత్ సక్తు ఇది శబ్దః నిష్పద్యతే. సక్తుర్నామ కిమిత్యుక్తే భృష్టయవాది చూర్ణః ఇతి. ప్రకృతే అస్య అర్థః న వస్తుతః సక్తు శబ్దస్య సహ అర్థः अस्ति. ప్రకృతే మంత్రే తు సక్తు శబ్దస్య అర్థः భవతి దుర్ధావః అర్థాత్ దుశ్శోధ్యః ఇత్యర్థः. అథవా సక్తు శబ్దः అన్యథా నిష్పాదితः యథా కసగతౌ ఇతి ధాతోః తున్ ప్రత్యయే పృషోదరాదీని యథోపదిష్టం ఇది సూత్రేణ కస్ ఇత్యత్ర వర్ణ వ్యత్యయ నామ సక తు సక్తు నామ వికసితః ఇత్యర్థः. పునః అత్రాపి శంకా యాతి కసధాతోః గతిః ఇత్యర్థः, అత్ర తు వికసితః ఇత్యర్థः కథం ఇత్యుక్తే ధాతూనాం అనేకార్థత్వాత్ ఇది పూర్వోక్తమేవ సమాధానం. తిత ఉ ఇది శబ్దः అత్ర శ్రూయతే. తన్యంతే భృష్టయవాః అస్మిన్ ఇత్యర్థే తను విస్తారే ఇత్యస్మాత్ ధాతోః తనోతేర్డ ఉహు సన్వచ్చ ఇత్యునాది సూత్రం. తేన సూత్రేణ తన ధాతోః డ ప్రత్యయో భవతి. సన్వద్భావః ఇత్యుక్తే డ ప్రత్యయస్య నామ సన్ ప్రత్యయే యథా కార్యాణి భవంతి డత్ ప్రత్యయే పరేపి తాని కార్యాణి భవంతి ఇత్యుక్తే సన్ ప్రత్యయే పరే సను సూత్రేణ ద్విత్వముక్తం తదత్రాపి భవతి. తేన తన్ తన్ అ డ ఇత్యత్ర డకార సంబంధలోపే తన్ తన్ అ హలాదిశేషః తను సన్యతః ఇది సూత్ర అభ్యాసకారసిత్వం తి తన్ అ డిత్వ సామర్థ్యాద్ అభస్యామిట ఉ ఇది భవతి. చాలినీ తిత ఉహ్ పుమాన్ ఇది కోశః. అతః తిత ఉహ్ నామ చాలని ఇత్యర్థः. ఏవం స్థితే వస్తుతః తిత ఉ ఇది శబ్దः ఇతః పూర్వముక్తయా రీత్యా చాలినీ తితః పుమాన్ ఇది కోశ ప్రామాణ్యేన పుంలింగే ప్రయోక్తవ్యः. కింటు అత్ర తు నపుంసకలింగే ప్రయోగः కృతः. అత్ర భాష్యకార ప్రయోగాత్ ఏవం రీత్యా క్లేబే ఇది. ఇత్థం నిష్పన్నం ఇదం రూపం పరిపవనం ఇత్యుక్తే పరిశోధన కరణార్థకం. నమ పరిశోధనే యత్ సాధనం తదర్థబోధకం భవతి అత్ర తిత ఇది శబ్దः. తతవత్ ఇది వర్తతే. తతవత్ నామ విస్తారయుక్త వస్త్వర్థకం భవతి. విసృతం విస్తృతం తతం ఇత్యమరకోశः. తున్నవద్వా అథవా బహుఛిద్రయుక్త వస్త్వర్థకమిదం రూపం.
तुन्नवत् इत्युक्ते तुदौ व्यथने इति धातोः क्तप्रत्यये तुदुत हृदाभ्यां निष्ठातोन पूर्वसुधः इति सूत्रेण दकारस्य स्थाने नकारादेशे कृते तुन् न तुन्न तुन्नवत् इति। धीराः वैयाकरणाः वाचम् अकरत अकृत इत्युक्ते अकृषत इत्युक्ते अपशब्देभ्यः विविक्तां वाचं शुद्धां कृतवन्तः तत्कारणेन शुद्धचित्ताः ते वैयाकरणाः अत्र इत्युक्ते अत्र इत्यर्थः। दीर्घः कथम् इत्युक्ते रुचि तु नु घ छु तं कुत्रोरुष्यमाणाम् इति सूत्रेण अत्र इत्यत्र अन्ते यः अकारः वर्तते तस्य अकारस्य अनेन सूत्रेण दीर्घः क्रियते। अत्र नाम कुत्र इति चेत् व्याकरण प्रतिपाद्य ब्रह्म प्रतिपादके शब्दे इत्यर्थः। सखायः इत्युक्ते समानख्यातयः भेदज्ञानं यदा निवृत्तं तदानीं सर्वम् एकमेव इति ते मन्यन्ते वैयाकरणः। अतएव ते सख्यानि इत्युक्ते सायुज्यानि। तच्च सायुज्यं कीदृशम् इति प्रश्ने समाधानमुक्तं य एष दुर्गो मार्गः इति नाम दुर्गमार्गप्राप्यं सायुज्यम् इति। एकगम्यः निर्विकल्पकज्ञानेनैव प्राप्तुं शक्यः अत एव दुर्गमत्वं। वाचि इत्युक्ते वेदाख्ये ब्रह्मणि या लक्ष्मीः इत्युक्ते अत्र सत्यं ज्ञानमनन्तं ब्रह्म इत्यादिषु वेदान्तवचनेषु परमार्थ ब्रह्म मात्र विषय अखण्डार्थरूपा सा लक्ष्मीः। येषाम् इत्युक्ते वैयाकरणानां वाचि स्थिता भवति लक्षणात् भासनात् परिवृढा इत्युक्ते अज्ञान निवर्तने सा समर्था भवति इति। स्थूलतः अयमर्थः अत्र वक्तुं शक्यते। ये शास्त्रतः ये इत्युक्ते ये वैयाकरणः शास्त्रतः प्रकृतिप्रत्ययविभागेन साधुशब्दान् ज्ञात्वा शास्त्रार्थज्ञानवन्तः मानसज्ञानेन असाधुशब्देभ्यः वाचं पृथक् कृतवन्तः ते तद्ज्ञानपूर्वकैः साधुशब्दप्रयोगैः शुद्धान्तःकरणाः अत्र यः एषः दुर्गः मार्गः ब्रह्मरूपः तत्र आत्मना सह समानख्यातयः इत्युक्ते समानख्यातः इत्युक्ते त्यक्तभेदभावनाः सख्यानि सायुज्यानि प्राप्नुवन्ति। कुतः इत्युक्ते यतः एतेषां वाचि इत्युक्ते वेदाख्ये ब्रह्मणि सर्वभासक ब्रह्मरूपा सा लक्ष्मीः अधि इत्युक्ते अधिकं निहिता भवति। सूक्ष्मतः विचारे सः शब्दः न ब्रह्मातिरिक्तः किन्तु ब्रह्मैव। एवं सर्वेषु शब्देषु ब्रह्मबुद्धौ जातायां तेनैव दृष्टान्तेन सर्वेषु अर्थेषु च वैयाकरणानां ब्रह्मबुद्धिर्भवति। अत्र सक्तुः इत्यत्र सचते भाष्यकारैः एवं व्याख्यातं सचतेः दुर्धावो भवति कसतेर्वा विपरीताद् विकसितो भवति तित उ परिपवनं भवति ततवद्वा तुन्नवद्वा धीराः ध्यानवन्तः मनसा प्रज्ञानेन वाचम् अकर्त अकृषत। अत्र सखायः सख्यानि जानते अत्र सखायः सन्तः सख्यानि जानते सायुज्यानि जानते। क्वा नाम एताः सर्वाः भाष्यपङ्क्तयः। य एष दुर्गो मार्गः एकगम्यः वाग्विषयः के पुनस्ते वैयाकरणाः। कुतः एतत् वैयाकरणाः एव कथं ब्रह्म प्राप्नुवन्ति इत्युक्ते भद्रेषां लक्ष्मीर्निहिताधिवाचि येषां वैयाकरणानां वाचि भद्रा लक्ष्मीः निहिता भवति। लक्ष्मीर्लक्षणात् भासनात् परिवृढा भवति। अनया रीत्या ते सुराः इत्यारभ्य विचारितेषु आनुषङ्गिकेषु त्रयोदशु प्रयोजनेषु
దశమం ప్రయోజనం సక్తుమివ ఇత్యాఖ్యం ఏతావతా విచారితం. అత్ర కించిత్ నివేదనీయమస్తి. శబ్దానుశాసనస్య ఆనుషంగిక ప్రయోజన ప్రతిపాదనావసరే చత్వారः మంత్రాः స్వీకృతాः. కే ఇత్యుక్తే చత్వారి శృంగా త్రయో అస్య పాదా ద్వే శీర్షే సప్తహస్తాసో అస్య త్రిధా బద్ధో వృషభోరోరవీతి మహోదేవో మర్త్యాన్ ఆవివేశ. ఏవం చత్వారి వాక్ పరమితా పదాని తాని విదుర్బ్రాహ్మణాయే మనీషిణః గుహా త్రీణి నిహితా నేంగయంతి తురీయం వాచో మనుష్యా వదంతి. ఏం తృతీయః మంత్రః ఉతత్వః పశ్యన్ నదదర్శ వాచం ఉతత్వః శృణున్ నశృణోత్యేనాం ఉతో త్వస్మై తన్వం విశస్రే జాయేపత్యే ఉశతి సువాసా. ఏం చతుర్థః మంత్రః ఇతః పూర్వముక్తః సక్తుమివ తిత ఉనా పునంతో యత్ర ధీరా మనసా వాచమకృత అత్రాసఖాయ సఖ్యాని జానతే భద్రేషా లక్ష్మీర్ నిహితాధివాచి. ఇత్యేతే చత్వారోపి మంత్రాః వస్తుతః వేదే అజ్ఞాధానాదు వినియుక్తాః. కింటు భాష్య ప్రామాణ్యాత్ శబ్దానుశాసనాద్ అధ్యయన ప్రయోజన ప్రతిపాదకాః అపి ఏతే మంత్రాః భవంతీతి భగవతా పతంజలినా సుష్ఠీదం వర్ణితం ఉద్యోతేపి సర్వమిదం సుస్పష్టం వర్తతే. ఇదానీం శబ్దానుశాసనస్య ఆనుషంగిక ప్రయోజనేషు ఏకాదశం ప్రయోజనం విచార్యతే సారస్వతీం ఇతి. యాజ్ఞికాః పఠంతి ఆహితాగ్నిరపశబ్దం ప్రయుజ్య ప్రాయశ్చిత్తీయాం సారస్వతీం ఇష్టిం నిర్వపేత్ ఇది. ప్రాయశ్చిత్తీయా మా భూమా ఇత్యధ్యేయం వ్యాకరణం సారస్వతీం ఇది భాష్యం. అత్ర యాజ్ఞికాః పఠంతి ఇత్యారబ్ధం. యద్యపి పూర్వతనే పాఠే అయం విషయः ఆగతः అథాపి కించిత్ స్మారయామి. యాజ్ఞికాః ఇత్యుక్తే యజ్ఞకాండభవాః శబ్దాః ఇత్యర్థः. యజ్ఞశబ్దాత్ భవార్థే అధ్యాత్మాదేష్ఠైష్యతే ఇతి వార్తికేన ఠై ప్రత్యయే ఆదివృద్ధౌ ఏకాదేశే చ యాజ్ఞికశబ్దः నిష్పద్యతే. ఏతావత్ యాజ్ఞికాః నామ యజ్ఞకాండభవాః వైదికాః శబ్దాः ఇత్యర్థः. అత్ర శంకా వాక్యం కథమస్తి యాజ్ఞికాః పఠంతి ఇతి. యాజ్ఞికాః నామ కः అర్థः ఉక్తः యజ్ఞకాండభవాః శబ్దాः ఇతి. శబ్దాः నామ అచేతనాः. మనుష్యాः దేవదత్తాదయः పఠంతి ఇత్యుక్తే పఠనకర్తృత్వం తేషాం భవతి. కింటు శబ్దానాం పఠనకర్తృత్వం కథం. యాజ్ఞికాః పఠంతి ఇత్యుక్తే యజ్ఞకాండభవాః శబ్దాः పఠంతి ఇతి శబ్దానాం కథం పఠనక్రియాయాం కర్తృత్వం ఇది శంక. తత్ర సమాధానముక్తం యథా ఋషిః పఠతి ఇది ప్రయోగः అస్తి. తత్ర ఋషిర్నామ వేదः ఇత్యర్థः. వేదः ఇత్యుక్తే శబ్దాత్మకः. అతః యథా ఋషిః పఠతి ఇత్యత్ర అచేతనేపి శబ్దే పఠనకర్తృత్వం స్వీకృతం తద్వత్ ప్రకృతేపి. ఏవమేవ అన్యః కశ్చన దృష్టాంతః శృణోత గ్రావాణః ఇది కశ్చన ప్రయోగः. అత్ర గ్రావా ఇత్యుక్తే పర్వతः ఇత్యేకः అర్థः, పాషాణः ఇత్యపరో అర్థः. ఉభావపి అచేతనం. శృణోత గ్రావాణः ఇత్యుక్తే అత్ర గ్రావాణం ఉద్దిశ్య శ్రవణక్రియా బోధ్యతే. కథం అచేతనానాం గ్రావాణాం తత్ర శ్రవణే కర్తృత్వం. అతః అచేతనస్యాపి అచేతనానామపి గ్రావాణాం కర్తృత్వం తత్ర అంగీకృతం చేతనత్వం ఆరోపితం తద్వత్ ప్రకృతేపి ఇది. అత్ర శృణోతగ్రావాణః ఇత్యత్ర ప్రసంగాత్ కించిదుచ్యతే. వస్తుతః శృణోతు శృణుతాత్ శృణుతాం శృణ్వంతు శృణు శృణుతాత్ శృణుతం శృణుత
इति लोड् मध्यमपुरुषबहुवचने शृणुत इति भाव्यम् किन्तु प्रयोगः अस्ति शृणोत कथमिदम् इति चेत् अत्र तप् तनप् तन थनाश्च इति सूत्रेण मध्यमपुरुषबहुवचने त इत्यस्य स्थाने तनप् आदेशः क्रियते तेन इदं सिद्ध्यति इति तद्वत् यज्ञकाण्डभवाः शब्दाः पठन्ति इत्यर्थः एवञ्च चेतनत्वमत्र आरोपितम् अनन्तरम् आहिताग्निः इति शब्दः प्रयुक्तः आहितः इत्युक्ते स्थापितः अग्निः येन सह आहिताग्निः अस्यैव अग्न्याहितः साग्निकः अग्निहोत्री इति च पर्याय शब्दाः सन्ति श्रुतिविहित अग्निसंस्कारवान् इत्यर्थः आहिताग्निः इति शब्दस्य अयमर्थः अत्र किञ्चित् उच्यते अग्निहोत्रम् इति कश्चन यागविशेषः इदम् अग्निहोत्रं द्विविधं भवति कथम् इत्युक्ते माससाध्यं यावज्जीव साध्यञ्च इति द्वितीये नाम यावज्जीवनसाध्ये अग्निहोत्रे यागे अयं विशेषः अस्ति तदग्नौ यावज्जीवं प्रत्यहं प्रातः सायञ्च हवनं क्रियते प्रातरपि सायमपि किञ्च तदग्निना एव यागकर्तुः दाहः क्रियते इति अत्र विशेषः एवं स्थिते अग्नयः त्रिविधाः भवन्ति कथं गार्हपत्यः दाक्षिणाग्निः आहवनीयः इति भेदात् एतेषाम् आधानं नाम देशविशेषे तत्तन्मन्त्रैः स्थापनं नाम अग्नेः अथवा अग्नीनां स्थापनं तेषु अग्निषु पूर्वोक्तया रीत्या प्रातः सायञ्च अग्निहोत्रनामकः होमः कर्तव्यः अग्नये होत्रं होमः यस्मिन् कर्मणि इति बहुव्रीहिः अत्र यद्यपि अग्निहोत्रे यागे 10 द्रव्याणि सन्ति किन्तु सम्प्रति लोके 3 एव द्रव्याणि विनियोज्यन्ते यथा पयः तण्डुलः यवा गूर्वा एतैरेव त्रिभिः सम्प्रति अग्निहोत्रयागः अनुष्ठीयते एतावता किं जातम् आहिताग्निः इत्युक्ते वैदिकेषु उत्कृष्टः भवति आहिताग्निर्नाम तथात्वेपि नाम तस्य उत्कृष्टत्वेपि यदि सः अकस्मात् अपशब्दं प्रयुङ्क्ते चेत् तर्हि अवश्यम् अपशब्दप्रयोगस्य प्रायश्चित्तत्वेन सारस्वती इत्याख्याम् इष्टिम् अवश्यं समाचरेत् इति शास्त्रं ब्रूते 31 सरस्वती देवता अस्याः इत्यर्थे सास्य देवता इति सूत्रेण सरस्वती इति शब्दात् अण् प्रत्यये आदिवृद्धिश्च अनन्तरं टिड्ढाणे इत्यादि सूत्रेण स्त्रियाङ्गीपि सारस्वती इति भवति अनन्तरं यजदेवपूजा संगतिकरणदानेषु इति धातोः स्त्रियां तिन् इति सूत्रेण तिन् प्रत्यये ककारणकारी रणबन्धलोपे यजति इत्यवस्थायां यकारस्य वचिस्वपि यजादीनां इति सूत्रेण संप्रसारणे सूत्रेण पूर्वरूपे इजुति व्रश्च भ्रश्च सृज मृज यज राज भ्राज चशां शः इति सूत्रेण जकारस्य स्थाने षत्वे इषति ष्टुनाष्टु इति सूत्रेण ष्टुत्वे इष्टि इति रूपं सिद्ध्यति एतावता सारस्वतीम् इष्टिं निर्वपेत् इति इष्टिर्नाम यागः इत्यर्थः अनन्तरम् अपशब्दः इति आगतम् अपशब्दः नाम असंस्कृतः शब्दः अपशब्दः नाम अशास्त्रीयः शब्दः इत्यर्थः
यथा अमरकोशे उक्तम् अपभ्रंशोपशब्दः स्यात्, अपभ्रंशः इत्युक्ते वा अपशब्दः इत्युक्ते वा समानार्थकत्वम्। एवं स्थिते त एव शक्तिवैकल्यात् प्रमादालसतादिभिः अन्यथोच्चारिताः शब्दाः अपशब्दा इतीरिताः इति स्मृतिः। नाम वस्तुतः साधवस्ते शब्दाः, किन्तु शक्तिवैकल्यात् शक्तेः विकलता कारणेन, प्रमादेन कारणेन, अलसता कारणेन वा अन्यथा उच्चारिताः ते एव शब्दाः अपशब्दाः भवन्ति इति। त एव शक्तिवैकल्यात् प्रमादालसतादिभिः अन्यथोच्चारिताः शब्दाः अपशब्दा इतीरिताः। एवं स्थिते प्रायश्चित्तीया मा भूमा इति वर्तते। प्रायश्चित्ताय हिताः इत्यर्थे प्रायश्चित्त इति शब्दात् तस्मै हितम् इत्यधिकारे ऊर्ध्वाच्छः इति सूत्रेण छ प्रत्यये आयनेयी इत्यादि सूत्रेण छ इत्यस्य स्थाने ई आदेशे यस्य सूत्रेण अकारस्य लोपे च प्रायश्चित्तीय इति शब्दः निष्पद्यते। प्रायस्य इत्युक्ते पापस्य, चित्तं नाम विशोधनं यस्मात् इति बहुव्रीहि समासे प्रायश्चित्त शब्दः सिद्ध्यति। प्रायः पापं समुद्दिष्टं चित्तं तस्य विशोधनम् इति मनुस्मृतिः। एवं स्थिते प्रायचित्त इति शब्दद्वयम् अनयोः द्वयोः शब्दयोर्मध्ये विशिष्य चित्त इति शब्दे चकारात् प्राक् प्रायस्य चित्ति चित्तयोः इति सुडागमे कृते अर्थात् सकारे स्तोश्चुनाश्चु इति सूत्रेण स्चुत्वेन शकारे च प्रायश्चित्त शब्दः निष्पद्यते। एवञ्च यः आहिताग्निः अपशब्दं प्रयुङ्क्ते सः तेन दोषेण प्राप्तस्य पापस्य प्रायश्चित्ताय सारस्वतीम् इष्टिम् आचरेत् इत्यर्थः। 34 कुतः ते अपशब्दः प्रयुक्तः? यद्यपि सः आहिताग्निः वैदिकेषु महान् भवति, तादृशेन महता कथम् अपशब्दः प्रयुक्तः इत्युक्ते व्याकरणाध्ययनाभावादेव। अत एव सारस्वती इष्ट्याचरणरूपं प्रायश्चित्तं तस्य आगतम्। वयमपि प्रायश्चित्तीयाः मा भूमा इत्येतदर्थं व्याकरणशास्त्रम् अस्माभिः अध्येतव्यम् इत्यर्थः। अनया रीत्या सारस्वतीम् इति 11 आनुषङ्गिकप्रयोजनं विचारितम्। अनन्तरम् आनुषङ्गिकप्रयोजनेषु 12 प्रयोजनं भवति दशम्यां पुत्रस्य इति। अत्र एवं भाष्यपङ्क्तयः याज्ञिकाः पठन्ति दशम्युत्तरकालं पुत्रस्य जातस्य नाम विदध्यात् घोषवदाद्यन्तरन्तस्थम् अवृद्धं त्रिपुरुषानूकमनरिप्रतिष्ठितं तद्धि प्रतिष्ठिततमं भवति। द्व्यक्षरं चतुरक्षरं वा नाम कुर्यात् न तद्धितम् इति न चान्तरेण व्याकरणं कृतस्तद्धितावाः शक्याः विज्ञातुं दशम्यां पुत्रस्य इति भाष्यम्। अत्रापि पूर्वत् याज्ञिकाः नाम यज्ञकाण्डभवाः शब्दाः इत्यर्थः। दशम्युत्तरकालम् इति वर्तते। दशम्याः उत्तरः दशम्युत्तरः। दशम्याः इत्युक्ते पञ्चमी। अत्र पञ्चमी भयेन इति सूत्रे भगवता भाष्यकृत पञ्चमी इति योगविभागः कृतः। अनेन योगविभागेन दशम्याः उत्तरः दशम्युत्तरः इति पञ्चमी तत्पुरुषसमासः सिद्ध्यति। ततः दशम्युत्तरः कालः यस्मिन् इति बहुव्रीहि समासः क्रियते। शिशोः
जननानन्तरं 10 दिनानि आशौचं भवति इति हेतोः 10युत्तरकालम् इत्युक्तम्। अर्थात् एकादशे दिवसे एकादशे अहनि इत्यर्थः। जातस्य इत्युक्ते उत्पन्नस्य पुत्रस्य नाम शिशोः नाम अर्थात् नामकरणं विदध्यात् कुर्यात् इति। अत्र नाम कीदृशं भवेत् इत्युक्ते तत्र भगवता भाष्यकृता उक्तं घोषवदाद्यन्तरन्धस्थम् इति। घोषवदादि इति समस्तपदम्। अत्र घोषवन्तः वर्णाः आदयः यस्मिन् इति घोषवदादि। सत्यं घोषवर्णाः नाम के इत्युक्ते एका कारिका स्तुरीते यथा खयां यमः कयः कः पू विसर्गः शर एव च एते श्वासानुप्रदाना अघोषाश्च वृण्णते कंठमन्येतु घोषास्य समृता नादभागिनः इति। एतां कारिकाम् आश्रित्य हश् प्रत्याहारबोध्याः वर्णाः ये भवन्ति तेषां वर्णानां घोषत्वेन व्यवहारः। ते च वर्णाः ह य व र ल ङ म ङ ण न झ भ घ ढ ध ज ब ग ड द इति वर्णाः ये भवन्ति एते एव घोषवर्णाः। एतेषु 20 वर्णेषु कोऽपि एकः वर्णः नाम्नः आदौ भवेत्। नाम यस्य शिशोः नामकरणं क्रियते तस्य नाम्नः आद्यक्षरम् एतेषु 20 एकं भवेत् इति। घोषवदादि इत्यस्य। अनन्तरम् अन्तरन्धस्थम् इति वर्तते। अन्तः इत्युक्ते मध्ये तिष्ठन्ति इति अन्तस्थाः यरलवाः। यरलवा अन्तस्थाः यस्मिन् इति बहुव्रीः। एतावत् किं जातं मध्ये अन्तस्थवर्णाः भवेयुः या रा ला वा इति 4 वर्णानां मध्ये एकः भवेत् इति। नाम अन्त्यः वर्णः कः इति तत्र न निर्दिष्टम्। आदिः वर्णः घोषवर्णः भवेत्, मध्यः वर्णः अन्तस्थः भवेत्। अनन्तरं त्रिपुरुषानूकम् इत्युक्तं। त्रयाणां पुरुषाणां समाहारः त्रिपुरुषम्। अत्र सनपुंसकम् इति सूत्रेण नपुंसकत्वे प्राप्ते तदपवादतया द्विगोः इति सूत्रेण ङीप् प्रत्ययः प्राप्तः। किन्तु पात्राद्यन्तस्य न इति वार्तिकेन तत्र स्त्रीत्वस्य निषेधात् पुनः नपुंसकत्वे त्रिपुरुषम् इति सिद्ध्यति। ततः त्रिपुरुषम् अनुकायति इत्यर्थे त्रिपुरुष इत्युपपद पूर्वकात् अनु इत्युपसर्ग पूर्वकात् कै शब्दे इत्यस्मात् धातोः मूल विभुजादिभ्यो उपसंख्यानमित्या प्रत्ययः। काकारस्य वन्दलोपः। अनन्तरं कै इत्यत्र ऐकारस्य स्थाने आदेशोपदे सूत्रेण आत्वं क्रियते। का आ आतोर्विड सूत्रेण का इत्यत्र आकारस्य लोपे त्रिपुरुषानुक आ त्रिपुरुषानुक। अनन्तरम् अत्र त्रिपुरुषानु इति उकारस्य दीर्घः श्रूयते। तत् कथमित्युक्ते अन्येषामपि दृश्यते इति सूत्रेण अनु इति उपसर्गे उकारस्य दीर्घः भवति। अनया रीत्या त्रिपुरुषानूकम् इति। नाम नामकरणे यः अधिकारी भवति पिता तस्य ये प्राचीनाः त्रयः पुरुषाः इत्युक्ते इदानीं यः नामकरणं कुरुते यजमानः तस्य ये पितृपितामह प्रपितामहाः भवन्ति तेषु 3 एकस्य नाम भवेत् इत्यर्थः। किञ्च नाम कीदृशं भवेत् इत्युक्ते अनरि इत्युक्ते न अना अना इत्युक्ते अमनुष्यः। तस्मिन् अनरि इत्युक्ते मनुष्य भिन्ने। तत् सः शब्दः कीदृशः भवेत् इत्युक्ते मनुष्यवाचकः न भवेत्।
అత్ర స్యుఃపుమాంసః పంచజనాః పురుషాః పూరుషా నరః ఇది కోశవచనసారేణ నృశబ్దః మనుష్యపర్యాయః అథవా అరిహి నామ శత్రుః న అరిహి అనరిహి తస్మిన్ శత్రుభిన్నే ఇత్యుక్తే అత్ర రిపౌ వైరి సపత్నారిద్విషద్వేషణదుర్హృదః ఇత్యేవం అరిశబ్దः శత్రుపర్యాయः అతః నామ కీదృశం భవేత్ ఇత్యుక్తే మనుష్యవాచకం న భవేత్ ఏవం శత్రువాచకం చ న భవేత్ ఇత్యర్థः ఆగతः తథా చ మనుష్యభిన్నే దేవతాదౌ మిత్రాదౌ వా ప్రతిష్ఠితం ప్రసిద్ధం నామ అర్థాత్ నామధేయం విదధ్యాత్ కుర్యాత్ ఇత్యర్థः అత్ర నామ ఆఖ్యాఖ్యేయభిధానం చ నామధేయం చ నామ చ ఇతి ఏతాదృశం నామకరణమేవ ప్రసిద్ధతాం భజతే నామ ఏతాదృశం శాస్త్రోక్తం నామధేయం యస్య శిశోః భవతి సః ప్రతిష్ఠితః భవతి అనంతరం ద్వ్యక్షరం చతురక్షరం వా నామ కుర్యాత్ ఇది నామ కీదృశం భవేత్ ఇత్యుక్తే ద్వ్యక్షరం అథవా చతురక్షరం నామ ద్వే అక్షరే యస్మిన్ తద్వ్యక్షరం బహురిః ఏవమేవ చత్వారి అక్షరాణి యస్మిన్ తత్ చతురక్షరం అతః నామధేయం కీదృశం భవేత్ ఇత్యుక్తే అక్షరద్వయయుతం అథవా అక్షరచతుష్టయుక్తం వా భవేత్ అనంతరం ఇతోపనియమః అస్తి కృతం ఇత్యుక్తే కృత్ ప్రత్యయాంతం నామ కుర్యాత్ న తద్ధితం తద్ధితాంతం నామ న కుర్యాత్ ఇది ఏవం స్థితే ఇదానీం సూక్ష్మతః వయం విలోకయామహే చేత్ అత్ర ఘోషవదాది ఇది వర్తతే అంతస్థం ఇది వర్తతే కృదంతం ఇది వర్తతే తద్ధితాంతం న కుర్యాత్ అతః ఏతాని సర్వాణ్యపి పదాని వ్యాకరణశాస్త్ర సంబద్ధాని అతః వ్యాకరణశాస్త్రస్య సుష్ఠు అధ్యయనం క్రియతే చేదేవ కే ఘోషవర్ణాః కే అంతస్థాః ఇత్యేవం రీత్యా అస్మాకం జ్ఞానం భవతి ఇది హేతోః నామకరణే యజమానస్య నామ శిశోః నామకరణస్య యజమానస్య తదాని యోగ్యతా భవతి సుష్ఠు వ్యాకరణాధ్యయనం కరోతి చేత్ అతః వ్యాకరణాధ్యయనం కర్తవ్యం ఇత్థం దశమ్యాం పుత్రస్య ఇది ద్వాదశం ప్రయోజనం విచారితం ఏతావత శబ్దానుశాసనస్య ఆనుషంగిక ప్రయోజనేషు ద్వాదశ ప్రయోజనాని విచారితాని ఇది శం